चन्दना चर्चितो शेषवन्द्योुवृन्दारकं चन्दनाचर्चितोदारपीनां सकं युधिरा चञ्चलापाङ्गनीराजितं मन्दरोद्धारी वृत्तोद्भुजा भोगिनं वासुदेवम् देवता मण्डला देवतामण्डलाखण्डमण्डलम् संहार लीलाविलासम् पुष्टषाड् पुण्य सद्विग्रगोल्लासिनम् पुष्ट निःशेष संहार कर्मोद्यतम् प्रीणयामो वासुदेवम् देवतामण्डलाखण्डमण्डनम् प्रीणया संसाधकं सन्नतालौकिकानन्ददश्रीपदं हिन्नः कर्माशयप्राणिसम्प्रेरकं तन्न किं वेति विद्वत्सु मीमांसितं इणयामो वासुदे दं क्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् क्रीणया केनापि न क्वापि प्रत्ययो यद्गुणेषु उत्तमानां परः सत्यसङ्कल्पये को वरेण्यो वशी मत्यनूनैः सदा वेदवादोदितः पश्यताम् दुःखसन्ताननिर्मूलनम् दृश्यतां दृश्यताम् इत्यजेषार्चितम् नश्यताम् दूरकम् सर्वदाप्यात्मकम् पश्यताम् स्वेच्छया सज्जने स्वागतम् विणयामो वासुदेवम् देवतामण्डल जं यः सर्जाजमप्रियाकृतिम् इग्रगो यस्य सर्वे गुणायेव हि उग्र आद्योऽपि यस्यात्मजाग्रियात्मजग सदृशीतः सदा परं दैवतं क्रीणयामो आसुदेवम् अच्युतो यो गुणैर्नित्यमेव प्रच्युतो प्रच्युतोशेषतोषैः सदा पूर्तितः उच्यते सर्ववेदोरुवादैरजः स्वर्च्यते ब्रह्मरुद्रेन्द्रपूर्वैः सदा पीणयामु वासुदेवम् देवतामण्डलाखण्डमण्डलम् प्रीणयामो वासुदेवम् कार्यते येन विश्वं सदा जादिकं वार्यते शेषदु खं निजध्यायिनां पार्यते सर्वमन्यैर्नयत् पार्यते कार्यते चाखिलं सर्वभूतैः सदा पीणयामो वासुदेवं देवतामण्डलाखण्डमण्डनम् स्मृते संक्षयम् सर्वदा यान्ति अत्याविशुद्धात्मनां सर्वगुरुवादिनिर्बाण संस्थानदः कुर्वते कर्म यत्पीतये सज्जना प्रीणयामो आसुदेवम् देवतामण्डलाखण्डमण्डलम् प्रीणया